श्रीगुरुभ्यो नमः। हरिः ओम्। श्लोकाध्ययनम् इत्याख्यायां मालिकायाम् अद्यतनश्लोकः अत्र विद्यते युष्माकं पुरतः। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। एतस्य श्लोकस्य पदच्छेदं जानीमः। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमः वै ब्रह्मनिधये वासिष्ठाय नमो नमः। नमः नमः। एतस्य अन्वयः एवमस्ति। व्यासाय विष्णुरूपाय नमः, व्यासरूपाय विष्णवे नमः, ब्रह्मनिधये वासिष्ठाय नमो नमः। नमः वै। अयञ्च अर्थः अत्र विद्यते। अत्र व्यासमहर्षये नमो नमः इति वयं वदामः, ध्यानं कुर्मः। सः कीदृशः वर्तते? सः विष्णुरूपः वर्तते। तस्मै विष्णुरूपाय व्यासाय नमः। व्यासाय विष्णुरूपाय नमः। व्यासाय नमः। सः विष्णुरूपः वर्तते। पुनश्च विष्णवे नमः। व्यासरूपाय विष्णवे नमः। वयं विष्णुं प्रति प्रणामं समर्पयामः, नमांसि वदामः। सः व्यासरूपेण आगत्य अस्मान् बहुधा उपकृतवान्। अतः तादृशाय विष्णवे नमः। एषः ब्रह्मनिधिः वर्तते। ब्रह्मतत्त्वं बोधितवान् ब्रह्मसूत्राणाम् उपदेशद्वारा। अतः सः ब्रह्मनिधिः वर्तते। तादृशाय नमो नमः। एषः वसिष्ठकुले जातः, वसिष्ठस्य नप्ता अस्ति। अतः एषः वासिष्ठः अपि अस्ति। वसिष्ठस्य गोत्रे उत्पन्नः इति कारणतः अपि वासिष्ठः अस्ति। तस्मै वासिष्ठाय नमो नमः, प्रणामः इति एतस्मिन् श्लोके प्रार्थना विद्यते। अयं श्लोकः अनुष्टुप् छन्दसि वर्तते। एकवारं गायाम। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। एतस्य कण्ठपाठं कुर्वन्तु। शुभमस्तु। अग्रिमं श्लोकं स्वीकृत्य पुनः आगमिष्यामि। धन्यवादः।